माता पृथ्वी देव तत्रावः सोमसुतो मयो भुवस्वश्रेणुतं दीक्षयायों त्वमिषाणं जगतस्तुखपदिं दियञ्जामवशे हुं महे मुखयानो यथा विद्सामदा व्रीदे रथिता पारुलदः स्वस्तये स्वस्तिना इन्द्रो विरसवाः स्वस्तिनः भोगा विश्ववेदाः स्वस्तिनस्तारयो अरिष्टनेमिहे स्वस्तिनो बृहस्पते दधातो बृहस्पतिर्मरुतः बृहस्पतिर्मातरः असुरं जावानो विदधे घोरमयः रवेणि जिह्वा मानवः सोरजसो विश्लेषो देवाय अवसागमनीह भद्रं करेभिर्जयामदेव भद्रं पश्येमाभिर्विजत्राः स्थिरैरङ्गैस्तुष्टवागं सस्तनोभिर्षेमहि देवहितं ददायुः स्वतमेव शरदो अन्तिदेवाद्राणशक्राजरसन्दनो नाम पुरासो यतपितो भवन्ति महारोपचारे अदितिचोरतिरन्तरिक्षमदिति माता सपिता सगोत्रः विश्वे देवा अदिति पञ्चजना अदितिजातमदिति जनित्वं मध्ययोः शान्तिरन्तरिक्षगं शान्तिः विदधे शान्तिरापः शान्तिरोपदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिः ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः सनेहसे ततो नो अभयं कुरु सन्नः कुरु च वयोभयन्नः पशुभ्यः सुशान्तिर्भवतु। श्री महागणाधिपते नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वरीभ्यां नमः। वारिहिरण्यगर्भाभ्यां नमः। सञ्जीवपुरन्दारभ्यां नमः। मातृपितृचरणे कमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। वस्तुदेवताभ्यो नमः। आस्थानदेवताभ्यो नमः। सर्वदेवदेवेभ्यो नमः। सर्वे ब्राह्मणेभ्यो नमः। सुदुर्दैसहिताय श्री महागणाधिपते नमः। ओम हरेः ओम गणानान्त्वा गणपतिं नमामहे प्रियानान्त्वा प्रियपतिं नमामहे निधीनान्त्वा निधिपतिं नमामहे वसो ममयाः मदानिगपदं मातमयासि गर्भं अम्बे अम्बिके अम्बालिके नमः कश्चनः ससतः सुभद्रिका